दशकम् 73 मधुरापुरी यात्रै निशमय्यतवादयानवार्तां वृषमाता परुबलबालिगाता किमिदं कथं निसीमाः समवेदा परिदेविदान्यकुर्वन् करुणानिधिरेश नन्दसूनोः कथमस्मान् विसृजेत् अनन्यनादाः वदनः किमुदैव मेवमासीत् इति तत्सदलमानदा विलेबुः चरमप्रगरे प्रतिष्ठमानः सगपित्रा निजमित्रमण्डले च परितापवरं निदम्बिनीनां शमयिष्यन् व्यमुदः सदायमेकम् अचिरादुभयामि सन्निधिं वो भविता दातुमयैव सङ्गमस्ये अमृताम्बुनिधौ निमञ्जयिष्ये द्रुतमित्यादलितवधूरकाशीं सविषादपरं सयाज्ञमुच्चैः अतिदूरं वनिताभिरीक्षमाणः मृदुतद्दिशि पादयन्नभाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोत वल्लभानां वनमातमृगं विषण्णवृक्षं समतीतो यमुनातटीमयातीति नियमाय निमज्जवारिणी त्वाम् अभिवीक्षा ददतेऽपि कान्दिनेयः शिवशोचनि किं नितं विभोस्ते ननु चित्रं तव लोकनं समन्दारे पुनरेष निमज्ज पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे हरिकम्बुगदाम्बुजे स्फुरन्तं सुरसिद्धौ गपदीतमानुलोके ततदा परमात्मसौख्यसिन्धो विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्या पुळगाभिदोयौ त्वाम् किमु शीदलिमा महाञ्जले गते पुळगोदाविरि चोदितेन तेन अधिहर्षनिरुत्तरेण दार्तं गदवति पवनेश पाहि मां त्वाम् ॐ श्री अक्रूरप्रियने नमः ॐ श्री वैकुण्ठदर्शनाय नमः शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारो गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिकृत्यानगम्यं वन्दे विष्णो भवभयकरं सर्वलोकैकनाथो सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।